अधुना चतुर्थपाठस्य आदर्शपुरुषः श्रीरामः इत्यस्य अभ्यासं कुर्मः। एकैकमेव पृच्छामि। अरुण ज्योत्स्ना महोदय, अस्तु। अरुण एन एन महोदय, राम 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 महोदय, राम राम राम। प्रश्नं पठामि, उत्तरं जानाति चेत् वदतु, अन्यथा अन्ते पश्यामि। रामायणस्य रचयिता कः? रामायणस्य रचयिता वाल्मीकिः। सम्यक्। दशरथस्य वंशः कः? दशरथस्य वंशः सूर्यवंशः। दशरथस्य कति भार्याः ताः काः? दशरथस्य तिस्रः भार्याः आसन्, ताः कौसल्या सुमित्रा कैकेयी च। सम्यक्। सुमित्रायाः तनयौ कौ? सुमित्रायाः तनयौ लक्ष्मणशत्रुघ्नौ। सम्यक्। उत्तराणि पश्यन्तु। अत्र उत्तरम् एवमपि शक्यते, सुमित्रायाः तनयौ लक्ष्मणशत्रुघ्नौ इत्यपि शक्यते, लक्ष्मणशत्रुघ्नौ सुमित्रायाः तनयौ। अस्तु, अग्रे गच्छामः। अरुण महोदय, राम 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 न अपरः अरुणा भगिनी वा? अस्तु, शुभोदयं भगिनी। हा नमस्ते भगिनी। नमस्ते। प्रश्नं पठामि, उत्तरं वदतु। भरतस्य माता का? भरतस्य माता कैकेयी। काभ्यां सह रामः वनम् अगच्छत्? सीतालक्ष्मणाभ्यां सह दण्डकारण्यम् अगच्छत् रामः। कः समुद्रस्य उल्लङ्घनम् अकरोत्? आञ्जनेयः समुद्रस्य उल्लङ्घनम् अकरोत्। श्रीरामस्य के के गुणाः अनुसरणयोग्याः सन्ति? श्रीरामस्य पितृवाक्यपरिपालना शौर्य भातृवात्सल्यादि गुणाः अनुसरणयोग्याः सन्ति। सम्यक्, धन्यवादः भगिनी। धन्यवादः। उत्तराणि पश्यन्तु। अस्तु, अग्रे गच्छामः। अरुणा कुमारी भगिनी, हरि ओम्। हरि ओम्। अस्तु, राम राम। भगिनी पर्याय पदानि। माता, पिता, माता पर्यायपदं, सिनोनिम्स्। जननी, जननी। तदनन्तरं गतवारं पठितम्। आम् आम्। सः, साकं, वानरः, मर्कटः, समुद्रः, सागरः, सूर्यः,
भास्करः अयोध्या न स्मरति अत्र अस्तु भार्या पत्नी आञ्जनेयः वायुपुत्रः सम्यक् उत्तराणि अवलोकयन्तु धन्यवादः भगिनी राम राम धन्यवादः अत्र हरिः इत्यपि वानरस्य पर्यायपदमस्ति केवलं विष्णुः इत्यर्थः नास्ति यथा सन्दर्भानुगुणं कः अर्थः स्वीकर्तव्यः इति ज्ञातव्यः जलधिः इति अस्ति तोयम् इत्यपि जलस्यैव पर्यायपदमस्ति तदानीं तोयनिधिः इत्यपि अस्ति चेत् पर्यायपदमेव भवति अथवा सलिलम् सलिलाब्धिः इत्यपि प्रश्नः भवितुम् अर्हति तदानीं सागरः इत्येव अर्थः अत्र अयोध्या इत्यस्य अवध् इत्यपि वदन्ति प्रायः बहुत्र उत्तरभारते अवध् इति प्रयोगः श्रूयते मोक्षदायिनी इति पुराणेषु उल्लिखितमस्ति साकेतपुरी इत्यपि अपरं नाम अत्र भार्या इत्यस्य पत्नी जाया द्वितीया एतत् त्रयमपि स्त्रीलिङ्गे अस्ति कलत्रमिति नपुंसकलिङ्गः दाराः इति पुल्लिङ्गः बहुवचनान्तः एव बहुवचने एव अस्य प्रयोगः यथा दाराः दारान् दारैः दारेभ्यः दारेभ्यः दाराणां दारेषु इत्येव नित्यबहुवचनान्तः दाराशब्दः प्रश्नः एवं शक्यते पत्नी जाया द्वितीया दाराः इति यच्छन्ति चेत् विजातीयपदं किम् आड्वर्ड् किं भवति दाराः इति भवति किमर्थं दाराः इति पुल्लिङ्गे अस्ति अन्यत् पत्नी जाया द्वितीया इति स्त्रीलिङ्गशब्दः एवमपि प्रश्नः कदाचित् भवितुं शक्यते अत्र आञ्जनेयः आञ्जनेयः इति अस्ति अस्य मारुतिः मरुत् इति वायोः पर्यायपदं वायुपुत्रः अथवा वायुतनयः सुतः पुत्रः इत्यस्य पर्यायपदमपि वायवात्मजः केसरीनन्दनः अञ्जनीपुत्रः एवम् इत्यादि अपि नामानि सन्ति अग्रे गच्छामि अर्चना भगिनी राम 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 वाक्यं वक्तुं प्रयत्नं करोति वा सः समम् हा वाक्यं यथा तत्र पाठ्यपुस्तके सः सीता आगच्छति सम्यक् रामस्य रामस्य भ्रातृः लक्ष्मणः रामस्य भ्रातृलक्ष्मणः भ्राता लक्ष्मणः भ्राता ओके सम्यक् भङ्क्त्वा प्रयत्नं करोतु भङ्क्त्वा ऐ डोंट नो द मीनिंग भङ्क्त्वा ब्रोकन ब्रोकन ओके नॉट एबल टू मैन अस्तु नमः नमः सीताय नमः रामाय नमः कृष्णाय नमः सीताय नमः सीतायै नमः ओके ओके सीतायै नमः रामाय नमः कृष्णाय नमः आसीत् रामः सिंहासने आसीत् अस्तु
अगच्छत आगच्छत अगच्छत अगच्छत ओके इवेंट इवेंट ओके रामः वनम अगच्छत सम्यक हत्वा हत्वा रामः रावण रामाय रावण रावणे हत्वा किं कृतवान् हत्वा हत्वा इज किल्ड हां आफ्टर he killed what did he do rama killed ravana rama astu pashyamaha akarot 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 is done not able to astu atra vakyani pashyantu अस्तु धन्यवाद भगिनी छात्राः शिक्षकैः सह प्रवासं गच्छन्ति गतकक्षायाम् उक्तवती लेखनं कथं करणीयम् इति वदामि इति अत्र अनुस्वारः अस्ति प्रवासं इत्यत्र अनुस्वारः अस्ति किमर्थम् अस्ति अग्रे गच्छन्ति इत्यत्र व्यञ्जनाक्षरम् अस्ति व्यञ्जनम् ग इति कवर्गः व्यञ्जनम् अतः अनुस्वारः भवति अत्र अगच्छत् इति षष्ठं वाक्यं पश्यन्तु कार्यालयम् अगच्छत् अगच्छत् इत्यत्र अ इति स्वरः अतः अत्र अनुस्वारः न भवति परन्तु अर्धमकारः भवति तदनन्तरम् अत्र कृष्णः कंसं हत्वा जनान् अरक्षत् कंसं कंस अत्र हत्वा इत्यत्र व्यञ्जनाक्षरम् अस्ति अतः कंसं इत्यत्र अनुस्वारः भवति अस्तु प्रथमतः वाक्यानि पश्यामः अस्य प्रथमस्य सह इत्यस्य छात्राः शिक्षकैः सह प्रवासं गच्छन्ति अस्य अर्थं ज्ञातवन्तः इति मन्ये रामस्य पत्नी सीता सरलमस्ति भङ्क्त्वा हिरण्यकशिपुः स्तम्भं भङ्क्त्वा नरसिंहम् अपश्यत् भङ्क्त्वा इत्यस्य त्रोटयित्वा भेद्य इति अर्थः भङ्क्त्वा नमः रामाय नमः गुरवे नमः यदि स्त्रीलिङ्गः अस्ति चेत् सीतायै नमः नमः इति यदा भवति तदा सर्वदा चतुर्थी विभक्तिः भवति रामाय इति चतुर्थी विभक्तिः उकारान्तः गुरुशब्दः चतुर्थी विभक्तिः गुरवे आकारान्तः स्त्रीलिङ्गः सीताशब्दः चतुर्थी विभक्तिः सीतायै ईकारान्तः स्त्रीलिङ्गः सरस्वतीशब्दः सरस्वत्यै एवं नमः इति यदा भवति तदानीं चतुर्थी विभक्तिः उपयोक्तव्यः आसीत् निर्मला सीतारामन् रक्षणामन्त्री आसीत् इदानीं किमस्ति वित्तमन्त्री अस्ति रक्षणामन्त्री नास्ति अधुना वित्तमन्त्री अस्ति अतः पूर्वं रक्षणामन्त्री आसीत् अगच्छत् शारदा प्रातः अष्टवादने कार्यालयम् अगच्छत् कृष्णः कंसं हत्वा जनान् अरक्षत् He saved the people. जनान् अरक्षत् बालकः स्पर्धार्थम् अभ्यासम् अकरोत् स्पर्धा कॉम्पिटिशन् स्पर्धार्थम् अभ्यासम्
अभ्यासम् इत्युक्ते प्राक्टिस् इति यद्वदामः स एव अर्थः अभ्यासम् अकरोत्। अग्रे गच्छामः। ए एस् स्वामिनाथन् महोदय हरि ओम् स्वामिनाथन् महोदय अग्रे अशोक् महोदय अशोक महोदय अस्ति वा? हाँ। रेखांकित पदमाश्रित्य प्रश्नम् लिखता। तस्य तिस्रः भार्याः आसन्। प्रश्नः कथम्? हरि ओम्। अशोक महोदय अस्ति वा? अस्तु। अग्रे ज्योतिलक्ष्मी भगिनी। नमस्ते भगिनी। नमस्ते। प्रश्नं निर्मातु भगिनी। आम भगिनी। तस्य तिस्रः भार्या आसन्। तस्य कति भार्याः आसन्? सम्यक्। कौसल्यायाः सुतः श्रीरामः। कस्याः सुतः श्रीरामः? सम्यक्। भरतस्य माता कैकेयी। कस्य माता कैकेयी? रावणः सीताम् अपाहरत्। रावणः काम अपाहरत्? सम्यक्। धन्यवादः भगिनी। धन्यवादः। अत्र प्रश्नाः कस्य तिस्रः भार्याः आसन् इत्यपि शक्यते, परन्तु रेखांकित पदम् अंडरलाइन यत्र अस्ति तत् आधारीकृत्य प्रश्नः निर्मातव्यः। कदाचित् समानवाक्यं भवति, परन्तु अंडरलाइन अत्र तृतीये भरतस्य माता कैकेयी इत्यत्र कैकेयी इत्यस्य अंडरलाइन अस्ति चेत् भरतस्य माता का इति प्रश्नः भवति। एवमेव रावणः इत्यत्र अंडरलाइन रेखांकनम अस्ति चेत् तदानीं कः सीता अपाहरत् इति प्रश्नः भवति। अस्तु, अग्रे गच्छामः। आदित्य महोदय बी आदित्य महोदय हरि ओम्। अग्रे भुवना विश्वनाथन भगिनी राम राम भगिनी राम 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 धातु लकार पुरुष वचनानि च लिखत। अपाहरत् अपाहरत् अपाहर अस्तु, लकारः कः इति वदतु। लङ् लकारः। सम्यक्। पुरुषः उत्तमपुरुषः प्रथमपुरुषः एकवचनम्। सम्यक्। अप इति उपसर्गः, ह्रीहरणे धातुः, परस्मैपदी, अपहरति इति लट्लकारे भवति, अपाहरत् इति लङ्लकारे भवति। धन्यवादः।
अग्रे अलभत जानकी भगिनी अस्तु चक्रधर महोदय राम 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 अलभत लभ धातु आत्मनेपदी लंग्लकारः प्रथम पुरुष एकवचन सम्यक् अत्र सामान्य स्तरे लभ धातुः इति वदामः परन्तु पाणिनीय अनुसारं शास्त्र दृष्ट्या दुलभः प्राप्तौ इति धातुः धन्यवादः अग्रे चलुवांबा भगिनी चलुवांबा भगिनी अस्ति वा अग्रे चंद्र महोदय अग्रे चंद्ररेखा मंत्री भगिनी यस नमस्ते मैडम स्मः अस धातु परस्मै पद लट लकारः उत्तम पुरुषः बहुवचनम् सम्यक् सम्यक् भगिनी थैंक यू अग्रे विजयलक्ष्मी भगिनी विजयसारथी क्षम्यतां विजयसारथी राम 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 निवसामः कः लकारः हरि ओम श्रूयते लकारः लट् लकारः पुरुषः उत्तम पुरुषः बहु सम्यक् नि इति उपसर्गः वसु धातुः लट् लकारः उत्तम पुरुष बहुवचनम् वस निवासे इति धातुः अत्र केवलं वस् इति स्वीकुर्मः अग्रे गोपाल कृष्णन महोदय अमारयताम सन्ति वा सर्वे अत्रैव अस्तु अग्रे धात्री भगिनी आम भगिनी हाँ अमारयत अमारयत अ उपसर्गः मार धातुः लंग्लकारः प्रथमपुरुषः बहु द्विवचनम् अमारयताम् सम्यक् अग्रे धृति भट्ट भगिनी अकरोत् नमस्ते नमस्ते अकरोत् कः लकारः लंग् लकारः पुरुषः वचनम् प्रथम पुरुषः एकवचनम् सम्यक् धातुं जानाति वा कृ धातु सम्यक् अत्र भजगोविन्दम् इति स्तोत्रं सर्वेपि श्रुतवन्तः तत्र नहि नहि रक्षति डुक्रीङ्करणे इति अस्ति अत्र परन्तु डुक्रीङ्करणे धातुः सामान्यतः कृ धातुः इत्येव व्यवहारं कुर्मः सामान्यस्तरे अग्रे
घनश्याम महोदय अगच्छताम अस्ति वा महोदय वि गोपालकृष्णन महोदय राम राम भगिनी राम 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 अगच्छताम गच्छताम लंग लकारः उत्तम पुरुषः बहुवचनम् अस्तु पश्यामः गम्लु धातुः गम्लगतौ धातुः परस्मैपदी लङ्लकारः प्रथमपुरुष द्विवचनम् अगच्छत् अगच्छताम् अगच्छन् अस्तु अग्रे धन्यवादः प्रकाश मोहिनी भगिनी नमो नमः प्रत्यागच्छत् लंग लकार प्रथम पुरुष एक वचन गम धातु उपसर्ग हाँ प्रति पुनः आ इति उपसर्ग द्वयम् अस्ति प्रति आ उपसर्ग गम्ल गतौ धातुः लंग लकार प्रथम पुरुष एक वचन सम्यक् अमार्यताम इज द्विवचन आमम अस्तु अस्तु एक वचन परिष्कारम करोमि भगिनी धन्यवादः धन्यवाद अस्तु अग्रे पश्यामः साई महोदय प्रवीण कुलकर्णी महोदय रचयिता रचयित्रु ऋकारान्त पुल्लिंगी प्रथमा एकवचनम् सम्यक् संस्कृति ही संस्कृति इकारान्त स्त्रीलिंगी प्रथमा एकवचनम् सम्यक् महोदय धन्यवादः अग्रे पद्मनारायण भगिनी राम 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 सुमित्रायाः सुमित्रायाः दिस इज आकारान्तः स्त्रीलिङ्गः पञ्चमी षष्ठी विभक्तिः एकवचनम् सम्यक् आज्ञया कंटिन्यू आम् आकारान्तः आई डोंट नो व्हाट लिंगम तृतीया विभक्तिः एकवचनम् सम्यक् अत्र आज्ञा इति आकारः अस्ति खलु तेन तेन हां स्त्रीलिङ्गः ओ स्त्रीलिङ्गः आई डिड नो दैट ओके थैंक यू अस्तु धन्यवादः यत्र यत्र आकारः अथवा ई इति दीर्घः भवति तत्र सर्वत्र स्त्रीलिङ्गः एव भवति एतद् अवगच्छन्तु अग्रे कृष्णप्रसाद महोदय लंकां अंत नपुंसलिंग एकवचन प्रथम द्वितीय एकवचन लिंग कः लिंग नपुंसलिंग स्त्रीलिंग लंका आकारः लंकां नहीं लंकामिति द्वितीया विभक्ति
अस्तु अग्रिमं सीतया सीतया आकारान्त स्त्रीलिङ्ग स्त्रिया विभक्ति एकवचनम् धन्यवाद अग्रे जयलक्ष्मी भगिनी राम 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 श्री रामस्य षष्ठी विभक्ति अकारान्तः राम शब्दः पुल्लिङ्गः सम्यक् धन्यवादः वेदसे वेदसे वेदस शब्दः नपुंसलिङ्गं सकारान्तः पुल्लिङ्गः पुल्लिङ्गः वा आम् वेदसे चतुर्थी विभक्ति सम्यक् धन्यवादः वेदस् अत्र वेदस् इत्यत्र सकारः श्रूयते खलु तेनैव सकारान्तः इति ओके उच्यते वेदसे मीनिंग हरि ओम मीनिंग वेदाः इति ब्रह्मा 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 वन मोर डाउट आई हैव मीनिंग फॉर प्रवासम प्रवासम टूर और पिकनिक ओके ओके धन्यवाद अस्तु धन्यवाद अग्रे अत्र अन्यलिङ्गम् इति अस्ति अन्यलिङ्गम् इत्युक्ते सामान्यतः पुल्लिङ्गः स्त्रीलिङ्गः इत्येतेषामेव व्यवहारः भवति अतः तेन आधारेण एव अत्र मया अन्यलिङ्गं निर्दिष्ट अन्यलिङ्गः कः इति निर्दिष्टः निर्दिष्टं तिस्रः इति स्त्रीलिङ्गे अस्ति त्रयः इति पुल्लिङ्गे त्रीणि इति नपुंसकलिङ्गे भवति भार्या पत्नी इति अर्थः पुल्लिङ्गे भर्ता भर्ता इत्युक्ते पतिः तृतीयमस्ति पतिः इति पतिः पत्नी अस्य अस्याः सर्वनामशब्दानां पुल्लिङ्गे तथा नपुंसकलिङ्गे तृतीयविभक्तितः समानरूपाणि भवन्ति उदाहरणार्थं तत्शब्दं जानन्ति भवन्तः तत्र तत्शब्दस्य पुल्लिङ्गे नपुंसकलिङ्गे षष्ठी विभक्तौ तस्य इति समानं रूपं भवति अतः मया अत्र अन्यलिङ्गम् इत्यनेन अस्याः स्त्रीलिङ्गः स्वीकृतः यदि अस्य इति लिखन्ति चेत् आवरणे इन् द ब्राकेट् भवन्तः नपुंसकं नपुंसकलिङ्गः इति लेखनीयं भवति अन्यथा परीक्षकस्य यः वेल्युएशन् करोति तस्य भ्रमः भवति अग्रे भ्राता भ्राता ब्रदर् अग्रजः भगिनी यदि अग्रजः इति अस्ति चेत् तर्हि अग्रजा राक्षसः राक्षसः राक्षसी तनयः तनया ताः सा ते ताः ताः इति बहुवचनं तच्छब्दः स्त्रीलिङ्गः बहुवचनं ते सः तौ ते पुल्लिङ्गे ते इति भवति यदि तानि इति लिखन्ति चेत् आवरणे नपुंसकलिङ्गः इति लेखनीयः यथा अत्र पूर्वं मया अत्र प्रथमे त्रयः पुल्लिङ्गः त्रीणि नपुंसकलिङ्गः इति निर्दिष्टं तद्वत् नपुंसकलिङ्गं लिखन्ति चेत् आवरणे नपुंसकलिङ्गः इति लेखनीयं भवति अस्तु व्याकरणविशेषः समं पूर्वं वयं पठितवन्तः यत्र यत्र सः समं साकं सार्धम् इत्यादि अव्ययाः भवन्ति तदानीं तृतीया विभक्तिः भवति
सीतया समम् अत्र पाणिनिः किञ्चित् सूत्रं लिखति सहयुक्ते अप्रधाने इति तेन सूत्रस् तस्य सूत्रस्य आधारेण अथवा तेन सूत्रेण सह साकं सार्धं समम् इति एतेषां अव्ययानां योगे तृतीया विभक्तिः भवति उदाहरणं पश्यामः लता सीतया समं क्रीडति अत्र सीतया सह इत्यस्य अपि समानः अर्थः सेम मीनिंग सह साकं सार्धं समं सर्वेषाम् अपि समानः अर्थः गणेशः संतोष गिरीशाभ्यां समं अपठत् अत्र लंग लकारः अस्ति अतः समम् इति प्रयोक्तुं शक्यते वा आम शक्यते परन्तु समम् इति यदा भवति तदा तृतीया विभक्तिः भवेत् श्रीरामाय नमः पूर्वमेव उक्तं नमः इति अत्र भवति तदानीं चतुर्थी विभक्तिः भवति तत्र सूत्रं किम् अस्ति नमः स्वस्ति स्वाहा स्वधा अलं वषड्योगाच्च इति सूत्रमस्ति तेन सूत्रेण यत्र नमः स्वस्ति स्वाहा स्वधा अलं वषड् इति अव्ययानि भवन्ति तदानीं चतुर्थी विभक्तिः भवति स्वाहा इति प्रायः होमकरण सन्दर्भे रामाय स्वस्ति इत्यादि एते प्रायः पूजा सन्दर्भे एव उपयुज्यन्ते तदानीं भवन्तः यदा मन्त्रोच्चारणं कुर्वन्ति अवलोकयन्ति चेत् स्वयम् अवगच्छन्ति कुत्र चतुर्थी विभक्तिः अस्ति इत्यादि इदानीं ललितासहस्रनाम इत्यादि यदा सहस्रनाम वदामः तदानीमपि भवन्तः अवलोकयितुं शक्नुवन्ति उदाहरणं श्रीरामाय नमः गुरवे नमः दुर्गायै नमः आकारान्तः स्त्रीलिङ्गः दुर्गा शब्दः दुर्गायै नमः सरस्वत्यै नमः ईकारान्तः स्त्रीलिङ्गः सरस्वती शब्दः तथा च हरिशब्दं पठितवन्तः तत्र हरये नमः रवये नमः कवये नमः कृष्णाय नमः एवं वाक्यानि भवन्ति सीतालक्ष्मणाभ्यां सह अत्रापि पूर्ववत् समानमेव सहयुक्ते अप्रधाने इति सूत्रस्य आधारेण सहित्यस्य सहित्य अव्ययस्य योगे अप्रधानस्य तृतीया विभक्तिः भवति अप्रधानं किम् इति वदामि रामः वनम् अगच्छत् अत्र कैकेयी किं पृच्छति रामः चतुर्दशवर्षाणि वनं गच्छेत् इति पृच्छति परन्तु रामः एकः एव गतवान् वा नास्ति तर्हि के तेन सह गतवन्तः सीता लक्ष्मणः अत्र सीता लक्ष्मण लक्ष्मणयोः वनगमनं न निश्चितं प्रधानं तेषां नास्ति रामस्य वनगमनं प्रधानमस्ति अतः सीतालक्ष्मणाभ्यां लक्ष्मणेन लक्ष्मणाभ्यां लक्ष्मणैः इति तृतीया विभक्तिः अत्र द्विवचनमस्ति सीता पुनः लक्ष्मणः द्वौ स्तः इति कारणेन सीतालक्ष्मणाभ्यां सह सीतालक्ष्मणयोः प्राधान्यं नास्ति अतः अप्रधानस्य तृतीया विभक्तिः भवति अग्रिम उदाहरणे पुत्री मात्रा सह देवं पूजयति अत्र माता प्रतिदिनं देवपूजां करोति परन्तु अद्य का आगता पुत्री अपि पूजां कुर्वती अस्ति विशिष्य अतः माता
इति अप्रधानं भवति, पुत्री इति प्रधानं भवति। अतः अप्रधानस्य मातृशब्दस्य तृतीया विभक्तिः भवति। अग्रिमं पुत्रेण सह आगतः पिता। अत्र एकम् अस्माकं यथा उदाहरणं पेरेंट्स मीटिंग इति सर्वत्र शालासु भवति एव। यदा पेरेंट्स मीटिंग भवति तदानीं पोषकः यः पिता अथवा माता, या माता अस्ति तया अथवा तेन गन्तव्यं, पोषकेन तत्र गन्तव्यम्। अतः पेरेंट्स मीटिंग पोषकमेलने पुत्रस्य प्राधान्यं नास्ति, सर्वथा नास्ति। अतः पुत्र शब्दस्य सः अप्रधानः इति कारणेन पुत्र शब्दस्य तृतीया विभक्तिः भवति, पिता इति प्रथमा विभक्तिः एव। अत्र किञ्चित् यदि व्याकरणांशः अधिकः उक्तः चेत् पुनः एकवारं पश्यन्तु, स्वयम् अवगच्छन्तु किमर्थम् एवमिति। अस्तु, अस्मिन् पर्याये अमरकोशः अस्ति, तत्र मर्कटः इत्यस्य पर्यायपदानि सन्ति। किं किम् इति पश्यामः। मिश्रा महोदय, हरिओम। हरिओम। राम राम राम। राम राम राम। पाठयामि, अनुवदतु महोदय। कपि प्लवंग प्लवग। कपि प्लवंग प्लवग। शाखा मृगवली मुखाः। शाखा मृगवली मुखाः। मर्कटो वानरः कीशो। मर्कटो वानरः कीशो। वनौकाः। वनौकाः। धन्यवादः। अत्र पदच्छेदः मया दर्शितः, कपिः प्लवङ्गः प्लवगः शाखामृगः। किमर्थं शाखामृगः? सः वृक्षात् वृक्षं, शाखात् शाखान्तरम् उड्डयनं करोति। From one branch to another branch, he jumps. The monkey jumps. अतः शाखामृगः। वलीमुखाः, मर्कटः, एतत्तु वयं जानीमः, वानरः इत्यपि जानीमः, कीशः एतदपि पर्यायपदं, वनौकाः वनेव तेषां पूर्वं वासः आसीत्। इदानीं प्रायः नगरेषु अपि वयं पश्यामः, अतः वनौकाः इति आसीत्। अग्रे रमेश महोदय, धन्यवाद महोदय। वलीमुखः मीनिंग जस्ट बिफोर दिस महोदय। वलीमुख इत्यस्यापि वानरसेव पर्यायपदं, तस्य वाली वाली इज इट बिकॉज़ ऑफ दैट वली? न न न न, तत् पुनः अग्रे वदामि अहम्। अस्तु महोदय। इदानीं सूर्यस्य पर्यायं, पर्यायपदं पश्यामः, पाठयामि, अनुवदतु महोदय। सूर सूर्यार्यमादित्य। सूर सूर्यम् सूर सूर सूर्य सूर्यर्य इति वदति। सूर्यर्य मादि मादित्य मादित्य द्वादशात्मा द्वादशात्मा दिवाकराः। पाठयामि महोदय। अत्र सूर्यार्य इति कुर्मः। सूर सूर्यार्यम् सूर्यार्यमादित्य।
सूर सूर्यार्यमादित्य द्वादशात्मदिवाकराः द्वादशात्मदिवाकराः भास्करहस्करब्रह्म प्रभाकरविभाकराः सम्यक् धन्यवादः महोदय अत्र पदच्छेदः मया दत्तः तद् अवलोकयन्तु अग्रे साई महोदय नमस्ते नमस्ते विकर्तनार्क मार्तण्ड मिहिरारुणपूषणः सम्यक् भगिनि अत्र पदच्छेदं पश्यामः प्रथमश्लोके सूरः सूर्यः अर्यमा आदित्यः द्वादशात्मा दिवाकरः भास्करः अहस्करः हस्करः इति न भवति अहस्करः ब्रह्मः प्रभाकरः विभाकरः द्वितीये श्लोके भास्वान् विवस्वान् सप्ताश्वः हरिदश्वः अत्र श्लोके त्यक्तः उष्णरश्मिः विकर्तनः अर्कः मार्तण्डः मिहिरः अरुणः पूषा इति पदच्छेदः नरसिंहन् महोदय द्युमनिस्तरनिर्मित्रभानुर्विरोचनः विभासुग्रहपतिः त्विषां पतिरहर्पतिः भानुर्हंसः सहस्रांशुः तपनः सवितारविः धन्यवादः अत्र पदच्छेदं पश्यन्तु द्युमणिः तरणिः मित्रः चित्रभानुः विरोचनः विभावसुः ग्रहपतिः त्विषाम्पतिः अहर्पतिः पूर्वम् अहस्करः इति आसीत् अत्र अहर्पतिः इति अस्ति भानुः हंसः सहस्रांशुः तपनः सविता रविः अत्र लोके सविता इति स्त्रीणां कृते नामकरणं कुर्वन्ति सः दोषः सविता इति पुल्लिङ्गशब्दः यथा पितृशब्दः भवति तद्वत् सवितृशब्दः अतः इतः परं यदा नामकरणं एकेपि सविता इति कुर्वन्ति चेत् तान् बोधयामः स्त्रीणां कृते कुर्वन्ति चेत् विशेषतः
सविता इति स्त्रीलिङ्गः न पुल्लिङ्गः इति वयम् अन्यान् बोधयामः.